To bring our evening to a close, we have one more Bharatanatyam performance by Kenisha Ramakrishnan. Kala Bhairava Ashtakam is choreographed by Sridevi Nrityalaya. Mahakala Bhairava Ashtakam is a powerful hymn from the Tantra Shastra. This Ashtakam is a salutation to Kala Bhairava, who is the Kshetrapala, the protector of Kshetra. Please welcome Kenisha onto the stage for a captivating finale. यक्षरूपं दश दिशि विदितं भूमिकम्पायमानम् संहारमूर्ति शिरमुकुटजटा शेखरं चन्द्रबिम्बम् दं दीर्घकायं विकृतनखमुखं सोर्ध्वरोमं करालम् पं पापनाशं प्रणमत सततं भैरवं क्षेत्रपालम् यं यक्षरूपं दश दिशि विदितं भूमिकम्पायमानम् संहारमूर्तिं चिरमुकुटजटा शेखरं चन्द्रबिम्बम् दं दीर्घकायं विकृतनखमुखं चोद्ध्वरोमं करालम् पं पापनाशं प्रणमत सततं भैरवं क्षेत्रपालम् भैरवाष्टकम् इदं पुण्यं षण्मासं यः पठे नरः स याति परं स्थानं यत्र देहो महेश्वरः इति महाकालभैरवाष्टकं सम्पूर्णम्।